विषयं प्रविशामः। धनुर्वेदः अस्माकं उपवेदेषु अन्यतमत्वेन धनुर्वेदः अत्यन्त सुप्रसिद्धः विषयः। तत्र धनुर्वेदविषयमधिकृत्य ज्ञातुं प्रयत्नं कुर्मः। तत्र धनुर्वेदविषय प्रवेशात् पूर्वं तत्र तपि युद्धानि किमर्थमागच्छन्ति, तपि युद्धानाम् आवश्यकता अस्ति वा, युद्धानि किमर्थं क्रियन्ते, किमर्थं भवन्ति, इदानीं वयं पश्यामः। एवम् एतादृशप्रश्नाः भवन्ति। तेषां प्रश्नानाम् आदौ समाधानं प्राप्य अनन्तरं विषयं प्रविशामः। अत्र सृष्ट्यादेः अद्यावधि धीराः तत्र विभिन्न युद्धविधानान् अनुसृत्य देशसंरक्षणाय निरन्तरं प्रयतन्ते। इदानीमपि स प्रयत्नः प्रचलत्येव भिन्नया रीत्या। तो युद्धानां प्रधानं कारणं किमस्ति इति महाभारतवचनात् ज्ञायते अस्माकं। तो हि भूमिः युद्धानां प्रधानं कारणम् अस्ति भूमिः इति। భీష్మపర్వణి ఉక్తమస్తి. నల్లది పడేసేయాలి. ఇప్పుడు కవిత బయట పెట్టు, రేపు పడేస్తా వాడి చేత. భూమౌ చ జాయతే సర్వం భూమౌ సర్వం వినశ్యతి భూమి ప్రతిష్ఠా భూతానాం భూమిరేవ పరాయణం యస్య భూమిస్తస్య సర్వం జగత్స్థావర జంగమానాం తత్రాతిగృద్ధా రాజానో వినిఘ్నంతేతరేతరం ఇది మహాభారతే భీష్మపర్వణ్యుక్తమస్తి. అతః యుద్ధాని ప్రజా సంరక్షణార్థం స్వరాష్ట్రస్య సంరక్షణార్థం కారయేన్ నృపః ఇది వృత్తహారీతస్మృతికారः వదతి. ప్రజా సంరక్షణార్థం స్వరాష్ట్రస్య సంరక్షణార్థం అవశ్యం నృపః యుద్ధాని కారయేత్ ఇతి. ఏవమేవ పరేణాభియుక్తశ్చ సర్వాత్మనా స్వం రాష్ట్రం గోపాయేత్ ఇది విష్ణుస్మృతి వచనేన జ్ఞాయతే. ఏవం ఈదృశయుద్ధేషు వీరస్య ధనుర్విద్యా నైపుణ్యం అత్యంతం ఆవశ్యకం అస్తి. తదర్థం ధనుర్విద్యాయాః అధ్యయనం ఆచార్యస్య సమీపే యథాశాస్త్రం కర్తవ్యం. ధనుర్విద్యాయాః స్వరూపం, తద్విధానం ఇత్యాద్యంశానాం జ్ఞానం అత్యంతం ఆవశ్యకమస్తి. ఏతాదృశ విజ్ఞాన అర్జనాయ ధనుర్వేదం అవశ్యం అధ్యేతవ్యం ఇది జ్ఞాయతే. తత్ర यतोहि भारतीय परंपरा एवं वर्तते. अस्माकं संस्कृते, विशेषतया संस्कृते सर्वेषां विषयाणां मूलाधारः भवति वेदः. वेदे सर्वं प्रतिष्ठितम् इत्युक्त्या ज्ञायते. एवं सर्वेषां वस्तूनां समेषां कर्मणां च निर्धारणं वेदाधारेणैव क्रियते अस्माभिः. तदेव उक्तं मनुस्मृतौ सर्वेषां तु नामानि कर्माणि च पृथक् पृथक् वेद शब्देभ्य एवादौ पृथक् संस्थांश्च निर्ममे इति. एवं सर्वेषां विज्ञानानामिव धनुर्वेदस्यापि मूलम् आधारः भवति वेदः. तत्र धनुर्वेदविषयः वेदेषु एवं प्रकारेण उपलभ्यते. धनुर्भाणाम् उत्पत्तिः यजुर्वेदे एवं उपवर्णितं वर्तते. तस्यान्वगतस्य सव्यात् धनुरजायत दक्षिणादिशवः तस्मादिशुं धन्वं पुण्यजन्मा यज्ञाजन्मा हि तमेकगुं सन्तं बहवो नाभ्युदृष्टुवन् तस्मादेकमिषुधन्विनं बहवो विषुधन्वानाभिदृष्णुवन्ति
सोऽस्मयत एवं प्रकारेण कृष्णयजुर्वेदे यज्ञपुरुषस्य विष्णोः वामहस्तात् धनुः एवं दक्षिणहस्तात् बाणाः उदभवन् इति। अतः यज्ञपुरुषोत्पन्नत्वात् धनुर्बाणौ पवित्रौ इति वर्णितमस्ति यजुर्वेदे। अतः यतोहि धनुर्वेदस्य मूलः अस्माकं वेदे एव उपलभ्यते इति ज्ञायते। धनुर्वेदः उपवेदः कस्य वेदस्य इति प्रश्नः। तत्र द्विधा दृश्यते अस्माकं वाङ्मये। धनूंषि तदादीन्यस्त्राणि विद्यन्ते ज्ञायन्ते अनेन इति धनुर्वेदः। धनुर्वेदः यजुर्वेदस्य उपवेदः इति चरणव्यूहे एवं प्रतिपादितं। चरणव्यूहः इत्याख्यः ग्रन्थः, तस्मिन् ग्रन्थे यजुर्वेदस्य उपवेदत्वेन धनुर्वेदः प्रतिपादितः। यथा ऋग्वेदस्योपवेदो आयुर्वेदः चिकित्साशास्त्रं, यजुर्वेदस्योपवेदो धनुर्वेदो युद्धशास्त्रं, सामवेदस्योपवेदो गान्धर्ववेदः सङ्गीतशास्त्रम्, अथर्ववेदस्य अर्थशास्त्रं नीतिशास्त्रं शस्त्रशास्त्रं, विश्वकर्मादि प्रणीतशिल्पशास्त्रम् इति भगवन् वेदव्यासः स्कन्दः कुमारो वाह इति। एवं चरणव्यूह ग्रन्थाधारेण यजुर्वेदस्य उपवेदः भवति धनुर्वेदः। एवं वसिष्ठधनुर्वेदे, यतोहि वसिष्ठधनुर्वेदः प्रसिद्धः ग्रन्थः, वसिष्ठधनुर्वेदे यजुर्वेदस्य अथर्ववेदस्य च उपवेदत्वेन उक्तमस्ति। तत्र प्रमाणमेवं वर्तते। परशुरामाय उवाच तामेव सरहस्यां वच्मिते हिताय गोब्राह्मण साधुवेदरक्षणाय च यजुर्वेदाथर्वसंहितां संहिताम् इति। वसिष्ठधनुर्वेदसंहिता तत्र प्रारम्भे एवं प्रकारेण उक्तमस्ति। एवं प्रकारेण वसिष्ठधनुर्वेद आधारेण यजुर्वेदस्य एवं अथर्ववेदस्यापि उपवेदत्वेन परिगणितं वर्तते धनुर्वेदः। एवं शुक्रनीतिसारग्रन्थेऽपि एवम् उक्तमस्ति, युद्धशस्त्रास्त्रकुशलो रचना कुशलो भवेत् यजुर्वेदोपवेदोऽयं धनुर्वेदो निगद्यते इति शुक्रनीतिसारग्रन्थः प्रसिद्धः ग्रन्थः। तस्मिन् ग्रन्थे एवम् उक्तमस्ति, यजुर्वेदस्य उपवेदत्वेन धनुर्वेदः प्रतिपादितः एव। एवं कोदण्डमण्डलमित्याख्यः धनुर्वेदग्रन्थः सुप्रसिद्धः वर्तते। यजुर्वेदोपवेदोऽयं धनुर्वेदो निगद्यते कोदण्डमण्डलम्। नीतिप्रकाशः अयं च शब्दः इति, नीतिप्रकाशः इति नीतिः अस्ति टैटिल् मध्ये इति कृत्वा वयं सुभाषितग्रन्थम् इति तत्र भ्रमम् अनुभवामः। किन्तु नीतिप्रकाशाख्यः ग्रन्थः धनुर्वेदसम्बद्धः, न तु सुभाषितग्रन्थः इति। तत्र उक्तमस्ति यजुर्वेदस्योपवेदो धनुर्वेद उदाहृतः, रुचोपवेदः आयुस्यात् साम्नो गान्धर्वमुच्यते, अथर्वणस्य भरतमिति वेदोपवेदकाः, खड्गविद्यादिकं यत्तु यजुर्वेदाङ्गं हि तत् इति नीतिप्रकाशिकायाम् उक्तमस्ति। अत्र नीतिप्रकाशिका ग्रन्थाधारेणापि यजुर्वेदस्य उपवेदत्वेन धनुर्वेदः प्रतिपादितः। एवं प्रकारेण धनुर्वेदः यजुर्वेदस्य उपवेदत्वेन प्रसिद्धः अस्ति इति ज्ञातम् येषां ग्रन्थानां प्रमाणैः। एवं धनुर्वेदः, यतोहि धनुर्वेदस्य शब्दं वयं पश्यामः। धनुर्वेदशब्दः यद्यपि धनुर्विद्याविषये रूढौ सत्यपि मुक्त अमुक्त मुक्तामुक्त यन्त्रमुक्त इत्यादि चतुर्विध आयुधानां विषये स्वीकर्तव्य इति ईशानसंहितायाम् उक्तमस्ति। धनुर्वेदः इति प्रसिद्धः शब्दः वर्तते। वयं धनुर्बाणसम्बद्धः विषयः इति सर्वरूढौ जगति एवं विद्यते। किन्तु रूढौ यद्यपि विद्यते, तथापि मुक्त अमुक्त मुक्तामुक्त यन्त्रमुक्त इत्यादि चतुर्विध आयुधानां विषये स्वीकर्तव्यः इति ईशानसंहितायाम् उक्तमस्ति। धनूंषि उपलक्षणेन धनुरादीन्यस्त्राणि विद्यन्ते ज्ञायन्त अनेनेति धनुर्वेदः इति। तो हि धनूंषि उपलक्षणेन धनुरादीन्यस्त्राणि, अस्त्राणि शस्त्राणि तत् अग्रे पश्यामः। एवं शुक्राचार्यः अपि धनुर्वेदशब्देन युद्धोपकरणानि
व्यूहरचना इत्यादि विषयाः ग्राह्याः इत्युक्तवान् शुक्रनीतिसारः। एवं प्रकारेण तत्र धनुर्वेदशब्देन एवं प्रकारेण एतादृशविषयाः सङ्गृह्यन्ते इति ज्ञायते। एवं अग्निपुराणानुसारं धनुर्वेदे रथ नाग अश्व पत्ति इति चतुष्पादाः भवन्ति। एतानाश्रित्य युद्धं पञ्चविधं भवति। यन्त्रमुक्तं, पाणिमुक्तं, मुक्तसन्धारितम्, अमुक्तं बाहुयुद्धम् इति। एवं तत्र इतः पूर्वम् आयुधविषये तत्र मुक्तानि अमुक्तानि इत्येवं प्रकारेण उक्तानि खलु आयुधविशेषाः। तत्र धनुर्वेदे अग्निपुराणानुसारं धनुर्वेदे एवं प्रकारेण उक्तमस्ति। रथ नाग अश्व पत्ति एते विषयाः उक्ताः सन्ति। एवं तत्र प्रमाणम् एवम् उल्लिखितं वर्तते। चतुष्पादं धनुर्वेदं वदे पञ्चविधं द्विजा रथनागाश्वपत्तीनां योधांश्चाश्रित्य कीर्तितं यन्त्रमुक्तं पाणिमुक्तं मुक्तसन्धारितं तथा अमुक्तं बाहुयुद्धं च पञ्चधा तत्प्रकीर्तितम् इति अग्निपुराणे एवम् उक्तमस्ति। एवं वसिष्ठधनुर्वेदेऽपि चतुष्पादाः एवम् उक्ताः। चतुष्टयपादात्मको धनुर्वेदः यस्य प्रथमे पादे दीक्षाप्रकारः, द्वितीये सङ्ग्रहः, तृतीये सिद्धप्रयोगः, चतुर्थे प्रयोगविधयः इति। तो हि अस्माकं वसिष्ठधनुर्वेदसंहिता एवं नीतिप्रकाशिका एवं नाम इदानीम् उपलभ्यमानाः ग्रन्थाः एते सन्ति। अन्ये च ग्रन्थाः केचन लुप्तप्रायाः, केचन न उपलभ्यन्ते, केचन कानिचन नामान्येव श्रूयन्ते इत्येवं प्रकारेण विद्यते। नीतिप्रकाशिकायां चतुष्प्रकाराः एवम् उक्ताः सन्ति। मुक्तं चैव ह्यमुक्तं च मुक्तामुक्तम् अतः परं मन्त्रमुक्तं च चत्वारि धनुर्वेदपदानि वै। धनुर्वेदः चतुष्प्रकारबोधकः। साक्षात् वेदस्योपवेदः धनुर्वेदः लुप्तप्रायेति इदानीं वयं न पश्यामः, नोपलभ्यते। किन्तु तत्र तदाधारेण लिखितग्रन्थाः एव इदानीं संस्कृतवाङ्मये उपलभ्यन्ते। तेषाम् आधारेण धनुर्विज्ञानबोधकाः धनुर्वेदनाम्ना प्रसिद्धाः वाङ्मये केचन ग्रन्थाः उपलभ्यन्ते। उपलभ्यमानानां ग्रन्थानां विषयाः पूर्णतया अनुपलभ्यमानानां ग्रन्थानां नाममात्रमेव अत्र उल्लिख्यते इति। इतः पूर्वमुक्तं कः धनुर्वेदस्य लक्षणं किमिति प्रश्नस्य समाधानम् इतः पूर्वं नीतिप्रकाशिका, वसिष्ठधनुर्वेदसंहिता एवं इतरग्रन्था प्रमाणैः ज्ञायते यत् धनुर्वेदः नाम केवलं धनुबाणसम्बद्धविषयः नास्ति, अन्येषां तत्र आयुधविशेषाः अपि अत्र उल्लिख्यन्ते इति इत्येवं विषयः ज्ञातः। तत्रापि आयुधानि कति प्रकारकाणि भवन्ति इति धनुर्वेदे शस्त्रम्, अस्त्रं, प्रत्यस्त्रं, परमास्त्रमिति चतुर्भिः प्रकारैः भवति इति केषाञ्चन मतम्। केचन धनुर्विदः आदानं, सन्धानं, विमोक्षः, संहृतिः चत्वारः इति वदन्ति। आद्यं मतमनुसृत्य शस्त्रम् अस्त्रम् एवं प्रकारेण आद्यं मतमनुसृत्य मुक्तामुक्तायुधानि एवं निरूप्यन्ते। मुक्तायुधानि, अमुक्तायुधानि। धनुर्वेदे आयुधानि मुक्तानि, अमुक्तानि, मुक्तामुक्तानि इति त्रिप्रकारकाणि भवन्ति। मुक्तानि एवं मुक्तायुधानि, अमुक्तानि हस्ते एव गृहीत्वा युद्धं क्रियते, तत्र अमुक्तायुधानि। मुक्तामुक्तानि एकम् अस्त्रं मन्त्रेण तत्र मन्त्रेण मुक्तं तत्र अस्त्रं सन्धीयते, पुनः पुनः आगच्छति मुक्तामुक्तानि इति। एवं प्रकारेण त्रिप्रकारकाणि भवन्ति इति नीतिप्रकाशिकायाम् उक्तमस्ति। मुक्तायुधानि बाणादीनि, अमुक्तादीनि खड्गादीनि, सोपसंहार अस्त्राणि, उपसंहारपूर्वक अस्त्राणि कानिचन भवन्ति, तत्र तानि मुक्तामुक्तानि इति उच्यन्ते। एवं प्रकारेण त्रिप्रकारकाणि आयुधानि भवन्ति। मुक्तानि, अमुक्तानि, मुक्तामुक्तानि इति। तत्र मुक्तायुधानां
द्वादश भेदाः उक्ताः तत्र धनुः, इषुः, बिण्डिवालः, शक्तिः, दृघणः, तोमरः, नलिका, लगुडः, पाशः, चक्रं, दन्तकण्टकः, मुसण्डुनि इति। तत्र एतेषाम् तत्र कानिचन आयुधानां स्वरूपं कथं भवति इति वयं तत्र ग्रन्थेषु तत्र तत्स्वरूपं कुत्रापि न लिख्य न वर्णितः, तथापि एतेषाम् आयुधानां नामानि दृश्यन्ते। तत्र पूर्वकाले एतेषाम् आयुधविशेषाणाम् उपयोगः आसीत्, निर्माणम् उपयोगः इत्यादि विषयाः आसन्। अमुक्तायुधाना 20 भेदाः सन्ति। वज्रमीली, परुशुः, गोशीर्षम्, असि, धेनुका, लवित्रम्, आस्तरः, कुन्तः, स्तूनः, प्रासः, पिनाकः, गदा, मुद्गरः, सीरः, मुसुलः, पट्टिशं, मौष्टिकं, परिघः, मयूखी, शतघ्निका इति। तत्र एतेषाम् आयुधानां विषये गदा, लवित्रं, परशुः एतान् आयुधविशेषान् वयं अस्माभिः ज्ञायते। तत्र एवम् अमुक्तायुधानां 20 भेदाः। सोपसंहाराणि अस्त्राणि दण्डचक्रं, धर्मचक्रं, कालचक्रं, ऐन्द्रचक्रं, शूलवतं, ब्रह्मशीर्षं, मोदकी, शिखरी, धर्मपाशं, वरुणपाशकः, पैनाकास्त्रं, वायव्यं, शुष्कं, आर्द्रं, शिखरास्त्रकं, क्रौञ्चास्त्रं, हयशीर्षं, विद्यास्त्रं, अविद्यास्त्रं, गान्धर्वास्त्रं, नन्दनास्त्रं, वर्षणं, शोषणं, प्रस्वापनं, प्रशमनं, संतापनं, विलापनं, मदनं, माणवास्त्रं, नामनं, तामसं, संवर्तं, मौसलं, सत्यं, सौरं, मायास्त्रं, त्वष्ट्रमस्त्रं, सोमास्त्रं, संहारं, मानसं, नागास्त्रं, गारुडास्त्रम् एवं शैवेशिके इति एवं प्रकारेण तत्र 43 भेदाः दृश्यन्ते सोपसंहारास्त्रस्य। उपसंहारास्त्राणि एवं सत्यवान्, सत्यकीर्ति, रभसा, द्रष्टा इत्येवं प्रकारेण तत्र 53 अस्त्रभेदानि, पैशाचास्त्रं, सौमनस्त्वं, विधूता, मकर, करवीर एवं प्रकारेण अत्र स्लैड् मध्ये भवन्तः द्रष्टुं शक्नुवन्ति। एवं प्रकारेण उपसंहारास्त्राणि एवं प्रकारेण सन्ति। एतावत् पर्यन्तं तत्र धनुर्वेदः नाम कः, धनुर्वेदे के विषयाः भवन्ति, प्रधानतया मुक्ता भेदेन आयुध विशेषाः 3 प्रकारकाः भवन्ति। तेषां विशेषाः के इति ज्ञातवन्तः। अनन्तरं धनुर्वेदवाङ्मये इदानीं संस्कृतवाङ्मये सर्वेषां शास्त्राणां तत्र प्रधानग्रन्थाः, मूलग्रन्थाः, प्रकरणग्रन्थाः एवं शतशः सहस्रशः एकैकस्य शास्त्रस्य उपलभ्यन्ते। एवं प्रकारेण धनुर्वेदग्रन्थाः अपि अस्माकं संस्कृतवाङ्मये उपलभ्यन्ते। तत्र आदौ अग्निपुराणे धनुर्वेद्या प्रसङ्गः 249, 50, 51, 52 तमेषु अध्यायेषु वर्तते। एवं 242 तमे अध्यायेपि राजनीतिकथने युद्धसम्बद्धविषयाः प्रस्ताविताः विद्यन्ते। 251, 252 अनयोः द्वयोः अध्यायोः धनोः प्रसङ्गेन साकं खड्गगदाद्यायुधानां तेषां भेदप्रकाराः विपुलं निरूपिताः वर्तन्ते अग्निपुराणे। एवं विष्णुधर्मोत्तरपुराणे द्वितीयखण्डे 177 अध्यायादारभ्य 182 अध्यायपर्यन्तं षडध्यायेषु युद्धव्यूहादिविषयाः, धनविनस्थानविशेषाः, इतर आयुधानां प्रसङ्गः विद्यते विष्णुधर्मोत्तरपुराणे। एवं तृतीयः वर्तते हरिहरचतुरङ्गम् इत्याख्यः ग्रन्थः अत्यन्तविरलतया उपलभ्यते। पञ्चमाध्याये धनुर्वेदप्रसङ्गः विद्यते। एवं कोदण्डमण्डनम् अयं च ग्रन्थः सम्पूर्ण धनुर्वेदसम्बद्धः ग्रन्थः। वसिष्ठधनुर्वेदः अयं च ग्रन्थः उपलभ्यते।
अस्य हिंदी भाषायां आङ्ग्लभाषायां तत्र ट्रान्स्लेशन्स् अपि उपलभ्यन्ते वसिष्ठधनुर्वेदः नीतिप्रकाशिका अयमपि धनुर्वेद स्वतन्त्रग्रन्थः इति वक्तुं शक्यते तत्र एतस्य ग्रन्थस्य आङ्ग्ल हिंदी अनुवादाः उपलभ्यन्ते शाङ्गधर संहिता नाम्ना अस्माकं वाङ्मये ग्रन्थद्वयम् उपलभ्यते एकः ग्रन्थः आयुर्वेदसम्बद्धः तत्र सर्वे वैद्यविषयाः उच्यन्ते द्वितीयः अस्ति शाङ्गधर संहिता एन्सैक्लोपीडिया रूपेण विज्ञानसर्वस्वग्रन्थरूपेण अस्माकं संस्कृतवाङ्मये उपलभ्यते तत्र अन्यैः विषयैः साकं धनुर्वेदप्रसङ्गः अपि उपलभ्यते तत्र धनुर्वेदविषयः 227 श्लोकेषु उपनिबद्धः वर्तते शाङ्गधर संहिता इत्याख्ये ग्रन्थे शिवतत्त्वरत्नाकरः भवन्तः जानन्ति एव शिवतत्त्वरत्नाकरः अपि तत्र एन्सैक्लोपीडिया रूपेण वर्तते सर्वे विषयाः अत्र उपलभ्यन्ते तत्र अत्रापि केचन अध्यायेषु पटलेषु तत्र धनुर्वेदविषयाः उल्लिखिताः वर्तन्ते अपराजितपुच्छा इति एकः ग्रन्थः अत्र अस्मिन् ग्रन्थेपि तत्र धनुर्वेदविषयाः सन्ति शिवतत्त्वरत्नाकरे इतः पूर्वम् उक्तं खलु 2, 3, 4 अध्यायेषु धनुर्विद्याविषयाः सन्ति एवं विश्वामित्रधनुर्वेदः अयं च ग्रन्थः तिरुपतिस्थ ओरियेण्टल् मैनुस्क्रिप्ट् लैब्ररी मध्ये वर्तते तत्र तस्य संख्या एवं प्रकारेण 7493 इति तत्र संख्या वर्तते एवं औषणसधनुर्वेदः इति जामदग्र्यधनुर्वेदः वैशम्पायनधनुर्वेदः शाङ्गधरस्य वीरचिन्तामणिः अयं च शाङ्गधरपद्धति इति ग्रन्थरूपेण मुद्रितः वर्तते सदाशिवस्य धनुर्वेदः अयं च प्रतिः दर्बार् ग्रन्थालये अस्ति इति तस्य संख्या 557 इति धनुर्वेदप्रकाशिका वीरेश्वरीयमिति अस्य अपरन्नाम विक्रमादित्यः दर्बार् ग्रन्थालये नेपाल् तत्र एवं संख्या वर्तते कोदण्डमण्डनम् अस्य प्रतिः रायल् एशियाटिक् सोसैटी मध्ये वर्तते कोदण्डशास्त्रम् एवं दिलीप भूभर्तु अस्य प्रतिः डक्कन् कालेज् मध्ये वर्तते एवं अपि च अन्ये ग्रन्थाः धनुर्वेदसम्बद्धग्रन्थाः एवं सन्ति धनुर्विद्यादीपिका धनुर्विद्यारामबाणप्रयोगः धनुर्विद्यचिन्तामणिः ईशानसंहिता कोदण्डचतुर्भुजः सारसङ्ग्रहः धनुर्वेदसारः धनुर्विद्यादीपिका धनुर्विद्यारम्भप्रयोगः इत्यादि धनुर्वेदग्रन्थाः दृश्यन्ते तत्र एते ग्रन्थाः नाम्ना केचन लभ्यन्ते केचन ग्रन्थाः मैनुस्क्रिप्ट्स् तत्र मातृका ग्रन्थालयेषु उपलभ्यन्ते एवं प्रकारेण एतेषाम् आधाराः सर्वेपि तत्र एनसीसी मध्ये वैल्यू नंबर 9 मध्ये पेज नंबर 224 मध्ये तत्र अस्माकम् उपलभ्यन्ते तेषाम् आधारेणैव एते ग्रन्थाः अत्र प्रतिपादिताः सन्ति यदि प्रायोगिकरूपेण वयं गच्छामश्चेत् सन्ति वा न वा इत्यादि विषयाः अस्माकं ज्ञायन्ते केवलं तत्र कैटलागर् आधारेणैव एते ग्रन्थाः अत्र उल्लिखिताः वर्तन्ते एवं नीतिप्रकाशिका इदानीं ग्रन्थत्रयं नीतिप्रकाशिका धनुर्वेदसंहिता तदपि एवं धनुर्वेदसंहिता इति धनुर्वेदसंहिता इत्येकं वसिष्ठेन विरचितः स प्रस्तावः एवं प्रकारेण वर्तते अथैकदा विजिगीषोर्विश्वामित्रोः राजर्षिः गुरुर्वसिष्ठमुभ्युपेत्य प्रणम्योवाच तस्य उपक्रमः एवं विद्यते ब्रूहि भगवन् धनुर्विद्यां श्रोत्रियाय दृढचेतसे शिष्याय दुष्टशत्रुविनाशाय तमुवाच महर्षि ब्रह्मर्षि प्रवरो वसिष्ठ शृणु भो राजन् विश्वामित्र यां सरहस्यां धनुर्विद्यां भगवन् सदाशिवः परशुरामायोवाच तामेव सरहस्यां वच्मि ते हिताय गोब्राह्मण साधु वेद संरक्षणाय यजुर्वेदाथर्व संहिताम् इति एवं तत्र उपक्रमः सः वसिष्ठः विश्वामित्राय कृत उपदेशरूपेण अयं च ग्रन्थः अस्माकं दृश्यते अथोवाच महादेवो भार्गवाय च धीमते तत्तेऽहं सम्प्रवक्ष्यामि
यथा तथ्येन संसृणु इति। एवं ग्रन्थेऽस्मिन् धनुर्दानविधिः, आचार्यलक्षणं, वेदविधिः, चापप्रमाणं, शुभचापलक्षणं, वर्जितधनुः, गुणलक्षणानि, शरलक्षणानि, फललक्षणम् एवं प्रकारेण अनध्यायाः इत्यादि विषयाः तत्र उक्ताः सन्ति। एवं अत्र स्लैड् मध्ये अस्त्राणि, अस्त्रसंस्कारः, पाशुपतास्त्रम्, औषधिः, तत्र संग्रामविधिः, व्यूहादिभिर्युद्धकथनं, व्यूहाः इत्यादि विषयाः तत्र उल्लिखिताः सन्ति नीतिप्रकाशकाख्ये ग्रन्थे। अग्निपुराणे इतः पूर्वम् उक्तं खलु, तत्र गदाध्यायुधानां विशेषाः भेदप्रकाराः एवं येषु अध्यायेषु उक्ताः सन्ति। विष्णुधर्मोत्तरपुराणेऽपि युद्धादिव्यूहा विशेषाः तत्र विस्तृततया उपवर्णिताः सन्ति। इदं धनुप्रशस्तिः यजुर्वेदे धन्वनाग इत्यः पूर्वमुक्तं खलु, नमो इषुमध्यो धन्वानेभ्यश्चवो नमो यावन्ति भुवि शास्त्राणि तेषां श्रेष्ठतरं धनुः धनुषां गोचरे तानि न तेषां गोचरो धनुः इति। एवं धनुर्वेद प्रयोजनं दुष्टदस्यु चौरादिभ्यः साधु संरक्षणं तथा धर्मतः प्रजापालनं धनुर्वेदस्य प्रयोजनम्। दुष्टदस्यु चौरादिभ्यः इतः पूर्वं वसिष्ठधनुर्वेदे उक्तं खलु, गोब्राह्मण संरक्षणार्थम् इत्यादि विशेषरूपेण उक्तमस्ति। अतः धनुर्वेदस्य प्रयोजनम् एवं भवितुमर्हति उक्तमस्ति तत्र ग्रन्थेषु। तत्र धनुर्भेदान् प्रवक्ष्यामि तत्तत् कार्यानुसारतः। धनुर्भेदाः अपि सन्ति। सर्वत्र एकविध धनुर्बाणानां प्रयोगः न क्रियते। एकैकस्य विशेषस्य एकैकः प्रकारः उपयुज्यते। एकैकप्रकारस्य धनोः उपयोगः क्रियते। तत्र प्रकारः एवं शाङ्गिकं त्रिणितं प्रोक्तं वैनवं सर्वनामितं वैतस्तिकं धनुशास्त्रं वैनवं तद्दिहस्तकम्। एवं शाङ्गिकं त्रिणतं वैनवं वैतस्तिकं दैवं मानुषं योगिकम् इत्यादि भेदेन तत्र धनुर्भेदप्रकाराः उक्ताः सन्ति। एतेषु सर्वेषां यतोहि धनुषां प्रयोगः क्रियते वा न वा इति अस्माकं न ज्ञायते, किन्तु एवं प्रकारेण एते त्रयः अत्यन्तं सुप्रसिद्धाः इति ज्ञायते। वैनवं तत्र वेणोः वेणुवृक्षस्य आधारेण क्रियते। शाङ्गिकम् एवं चापा इति एतेषां प्रकाराः एवं प्रकारेण विद्यते। एवं धनुर्दानविधिः राज्ञा राज्यस्य सुस्थिरतायै निरन्तरं शत्रुभिः सङ्ग्रामः करणीयः। तेषु सङ्ग्रामेषु जेतुं राज्ञा चतुरङ्गबलैः बहुविधयुद्धविधानान् अनुसरणीयं। तानि च युद्धानि धनुर्युद्धं, चक्रयुद्धं, कुन्तयुद्धं, खड्गयुद्धं, क्षुरिकायुद्धं, गदायुद्धं, बाहुयुद्धम् इति सप्तविधानि युद्धानि भवन्ति। सप्तविधेषु युद्धेषु प्रवीणं गुरुमेव आचार्यः इति कथयन्ति। चतुर्विधविद्यानुपुरं भार्गव इति, द्विविधयुद्धकौशलं योध इति, एकयुद्धनिपुणं गणक इति प्रकीर्त्यते। तत्र प्रवीणः आचार्यः, भार्गवः, योधः, गणकः। एवं धनुश्चक्रश्च कुन्तश्च खड्गश्च क्षुरिका गदा सप्तमं बाहुयुद्धं स्यादेवं युद्धानि सप्तधा इति वसिष्ठधनुर्वेदः। एवं आचार्याय योग्याय शिष्याय एवं तत्र उपदेशविधिः, धनुर्विद्यायाः उपदेशविधिः कथम् इति तत्र तस्य प्रकारः धनुर्वेदे वसिष्ठधनुर्वेदे एवम् उक्तमस्ति। हस्तादिशुभनक्षत्रेषु जन्मलग्नात् शुभस्थानयोगेषु तृतीयादिशुभतिथिषु रविवारादिशुभवारेषु होमादिभिः तत्र सन्तर्प्य सुरान् देवान् सन्तर्प्य अस्त्रविद्याम् उपदिशेत् आचार्यः शिष्याय योग्याय शिष्याय। एवं वेधाविधिः, यतोहि अभ्यासः करणीयः इति तत्र तस्य क्रमम् उपदिशन् एवं वदति वेधाविधिः। प्रथमं पुष्पवेधं, ततः परं मत्स्यवेधम्, अनन्तरं मांसवेधं क्रियात्। एतैर्विधैः पुंसां शराः सर्वसाधकाः भवन्ति।
एवमेव शरपात दिशा फलमपि उक्तमस्ति वसिष्ठधनुर्वेदे। अनन्तरं चापप्रमाणं चापं द्विविधं भवति। यौगिकं प्रथमं भवति यौगिकम्। इदं चापं केवलम् अभ्यासनिमित्तमेव उपयुज्यते चापं। द्वितीयं भवति युद्धचापं। युद्धे एव उपयुज्यते। धनुर्धरस्य धनुः निजबाहुबाणात् किञ्चिदूनं भवेत्। यतोहि यः प्रयोगं करोति तस्य बाहोः किञ्चिदूनं भवेत्, तादृशं चापं शुभङ्करं भवति इति। अर्धपञ्चमहस्तन्तु श्रेष्ठं चापं प्रकीर्तितं तद्विज्ञेयं धनुर्दिव्यं शङ्करेण धृतं पुरा। त्रिपर्वं पञ्चपर्वं वा सप्तपर्वं तथा पुनः नवपर्वं च कोदण्डं सर्वदा शुभकारकम्। एवं शुभचापलक्षणम् उक्त्वा अनन्तरं वर्जितधनुलक्षणम् उक्तम्। अतिजीर्णम् अपक्वं गुणहीनं गुणाक्रान्तं धनुं सर्वथा परिहरेत्। एवं वर्जितधनुलक्षणानि एवं उक्तानि सन्ति। एवं अग्निपुराणे धनुर्द्रव्यं त्रयं लोहं शृङ्गं दारु द्विजोत्तम दारु चाप प्रमाणं च श्रेष्ठं हस्तचतुष्टयम्। अग्निपुराणे अपि अयं च विषयः उक्तः अस्ति। एवं विष्णुपुराणे विष्णुधर्मोत्तरपुराणे अपि उक्तमस्ति लोहं शृङ्गं दारु एतेषां त्रयाणाम् आधारेण धनुर्निर्माणं करणीयम् इति। एवं ज्याद्रव्यं त्रितयं चर्म वंशभङ्गास्त्वचस्तथा। विष्णुधर्मोत्तरपुराणे त्रितयं चर्म वंशभङ्गास्त्वच त्वक्, यतोहि जन्तूनां त्वचा अपि क्रियते, अतः विष्णुधर्मोत्तरपुराणे ज्याद्रव्यस्य विषये उक्तमस्ति। शरस्य लक्षणानि एवम् उक्तानि सन्ति। शराः नाति स्थूलाः नाति सूक्ष्माः उपयोक्तव्याः। एते च स्त्री पुंनपुंसकभेदेन त्रिविधाः भवन्ति। तेषां लक्षणानि एवम् उक्तानि। अग्रस्थूलो भवेत् नारी, पश्चात्स्थूलो भवेत् पुमान्, समो नपुंसकज्ञेयः तल्लक्ष्यार्थे प्रशस्यते इति शरलक्षणम् उक्तमस्ति। शराः त्रिप्रकारकः, स्त्रीपुं नपुंसकभेदेन त्रिविधाः भवन्ति। अग्रस्थूलः भवति तद् नारी, पश्चात्स्थूलः भवति पुमान्, समः भवति चेत् नपुंसकः इति ज्ञेयः। फललक्षणं फलमित्युक्ते शरस्य अग्रभागः फलमिति कथ्यते। एते अग्रभागाः धनुर्वेदे विविधाः प्रोक्ताः। ते च आरामुखं, क्षुरप्रः, गोपृच्छम्, अर्धचन्द्रः, सूचीमुखः, भल्लः, वत्सदन्तः, द्विभल्लकं, कर्णिका, काकतुण्डः इति डिफ्रेण्ट् तत्र रूपेण भवति। गोपुच्छरूपेण, अर्धचन्द्ररूपेण तत्र तत् शरस्य अग्रभागः फलमिति कथ्यते। धनुषः प्रयोगविधिः। शरप्रयोगविधिः कथं कुर्यात् इति तत्र प्रश्नस्य समाधानम् एवं प्रकारेण उच्यते। शरप्रयोगविधिः, शरसन्धानविधिः, धानुष्कस्य शरप्रयोगसमये स्थितिः इत्यादि विषयाः भवन्ति। धनुप्रयोगविषये एवं एते त्रयः विषयाः भवन्ति। तत्र गुणमुष्टिः इति शरस्य पुष्टभागं विभिन्न अङ्गुलिसंयोगेन ग्रहणविधिः यः भवति तदुच्यते धनुर्वेदे गुणमुष्टिः इति। इतोपि अङ्गुल्या एव क्रियते खलु तस्य प्रयोगः, तत्र गुणमुष्टिः इति कथ्यते। तत्र गुणमुष्टिप्रकाराः एते भवन्ति। पताका, वज्रमुष्टिः, सिंहकर्णी, मत्सरी, काकतुण्डी, त्रयम्बका एवं एकलव्या इति सप्तभेदाः गुणमुष्टिभेदाः। तत्र श्लोकः एवं विद्यते। पताका वज्रमुष्टिश्च सिंहकर्णस्तथैव च मत्सरी काकतुण्डी च योजनीया यथाक्रमम्। पताकस्य लक्षणम् एवम् उच्यते।
दीर्घातु तर्जनी यत्र आश्रिताङ्गुष्ठमूलकम् एवम् अत्र चित्रे तस्य स्वरूपं वर्णितमस्ति पताका सा च विज्ञेय नालिका दूरमोक्षणे इति अस्य लक्षणं पताकायाः लक्षणम् अस्य अत्र चित्रे द्रष्टुं शक्नुवन्ति वज्रमुष्टिः अत्र पश्यन्तु तर्जनी मध्यमा मध्यमङ्गुष्ठो विशते यदि वज्रमुष्टिश्च सा ज्ञेया स्थूलनारा च मोक्षणे एवं प्रकारेण क्रियते च तर्हि तस्य नाम वज्रमुष्टिः इति सिंहकर्णिका अत्र पश्यन्तु अंगुष्ठपीडितं कुर्यात् तर्जनी नखरं तले अंगुलीत्रितयं स्थाप्यं मुष्टि स्यात् सिंहकर्णिका मानसोल्लासे तस्य लक्षणं तत्र उक्तमस्ति सिंहकर्णिका काकतुण्डी अंगुष्ठाग्रे तर्जन्याः मुखं यत्र निवेशितं काकतुण्डी तु सा ज्ञेया सूक्ष्मलक्ष्ये तु योजिता मत्सरी अंगुष्ठनखमूले तु तर्जन्यग्रं सुस्थितं मत्सरी सा च विज्ञेया चित्रलक्ष्यस्य वेधने इति मत्सर्याः लक्षणम् त्रयंबकम् पुंकस्योर्ध्वमधस्याच्चेत् तर्जनी मध्यमा स्थिता तथा पुंखमुखे मुखेंगुष्ठो मुष्टिस्त्रयंबको मतः एकलव्यः तत्र अत्र एकलव्यस्य तर्जनी मध्यमा मध्ये यत्र पुंख प्रपीड्यते अनामिका समायोगात् मुष्टि स्याद् एकलव्यकः इति मानसोल्लासेपि तत्र मानसोल्लासे त्रयंबक एकलव्यौ द्वौ तिर्यकोदण्डमार्गणे इति तत्र मानसोल्लासे उक्तमस्ति एवं प्रकारेण गुणमुष्टिभेदाः एवं प्रकारेण उक्ताः सन्ति तेषां चित्राणि एतावत्पर्यन्तं वयं दृष्टवन्तः धनुर्मुष्टिः इति अपरः शब्दः धनुर्धारणविधिः यः भवति तदुच्यते धनुर्वेदे धनुर्मुष्टिः इति धनुर्मुष्टिस्तावत् तुंग उपतुंग परिमंडल समधृति तलाश्रय सममुष्टि इति षड्भेदाः भवन्ति धनुर्मुष्टिः तुंगमुष्टिः अत्र पश्यन्तु एवं प्रकारेण धृतचापस्य हस्तस्य तर्जनी प्रोन्नता यदि तुंगो मुष्टिः समाख्यातः सत्युत्थाने शरासने यतोहि शरस्य उत्थाने एवं प्रकारेण तर्जनी एवं प्रकारेण क्रियते तस्य नाम तुंगमुष्टिः इति कथ्यते उपतुंगः दक्षिणाग्रं यदा चापं तिर्यक् प्राणहितं भवेत् उन्नतायां कनिष्ठायां मुष्टि स्याद् उपतुंगकः इति उपतुंगकः इतः पूर्वं तर्जनी अत्र अनामिका कनिष्ठिका एवं कनिष्ठिका उपतुंगस्य लक्षणम् एवं परिमंडलः अंगुष्ठमुन्नतं कुर्यान् मुष्टौ परिमंडले गुलिकादि व्यचेतस्य विनियोगं प्रदर्श्यते अत्र तत्र एवं प्रकारेण क्रियते अत्र चित्रे परिमंडलः इति तलाश्रयः तलेनाक्रम्यते चापं दृढाकर्षण कर्मणि मुष्टिस्तालाश्रयो नाम बलिनां संप्रदर्श्यते एवं प्रकारेण क्रियते तर्हि तलाश्रयः इति एवं समधृता एवं प्रकारेण तलेनाक्रम्यते चापं दृढाकर्षण कर्मणि मुष्टिस्तालाश्रयो नाम बलिनां संप्रदर्श्यते इति समधृता सममुष्टि अंगुल्यस्तु समश्चापे यस्मिन् अंगुष्ठपीडिताः सममुष्टि सविज्ञेयो दृढघाते प्रशस्यते इति सममुष्टेः लक्षणम् उक्तमस्ति धनुर्मुष्टि संधानं त्रिविधं प्रोक्तम् अथ ऊर्ध्वं समस्तदा योजयेत् त्रिप्रकारं हि कार्येष्वपि यथाक्रमम् तपि यथा अवसरानुगुणम् अधः
ऊर्ध्वं सम इति त्रिप्रकारतया भवति। अत्र पश्यन्तु समस्थानं समस्थौ वर्तते। अधः उपरिष्ठात् अधः दृश्यते अधसन्धानम्, ऊर्ध्वसन्धानम् उपरि ऊर्ध्वसन्धानम् एवं प्रकारेण क्रियते। एवं तत्र धनुवृष्टिसन्धानं त्रिप्रकारतया दृश्यते। अनन्तरं व्यायः, व्यायः इत्युक्ते प्रत्यञ्चाकर्षण व्याय इति एवं प्रकारेण क्रियते चेत् तर्हि तत्र तस्य नाम व्याय इति। कौशिककेशमूले वै शरशृङ्गे च सात्विकः, श्रवणे वत्सकर्णश्च ग्रीवायां भरतो भवेत्, हंसके स्कन्दनामा च व्यायाः पञ्च प्रकीर्तिताः। एवं प्रकारेण तत्र व्यायस्यापि नामानि दृश्यन्ते। तत्र कैशिक इति, सात्विक इति, वत्सकर्ण इति, भरत इति, स्कन्दः इति। अत्र पश्यन्तु कैशिक एवं प्रकारेण तत्र कर्णपर्यन्तं कर्णाद् इतोपि तत्र कैशिक इति। एवं सात्विक, अत्र पश्यन्तु डिफरेन्स्, सात्विक इति, भरत इति एवं तत्र उक्तानि सन्ति। एवं धानुष्कस्य स्थानं, धनुर्धारिणः स्थितिं स्थान इति नाम्ना अग्निपुराणे उक्तमस्ति। एतानि च स्थानानि समपदस्थानं, वैशाखस्थानं, मण्डलस्थानं, अलीढस्थानं, प्रत्यालीढस्थानं, विकटस्थानकं, विकटं सम्पुटस्थानकम् इति निर्दिष्टाः सन्ति। एवं विष्णुधर्मोत्तरपुराणे इतोपि तत्र वर्णिताः सन्ति। आलीढं, प्रत्यालीढं, विशाखा, समपदा, असमपदा, दर्दुरक्रम, गरुडक्रम, पद्मासना एवं प्रकारेण तत्र आलीढम् इति। आलीढं कथं भवति अत्र स्थानं पश्यन्तु। आलीढे तु प्रकर्तव्यं सव्यं चानुपुञ्जितं, दक्षिणं तु पुरस्ताद्वा दूरपाते विशिष्यते, हलाकृतिमयं यच्च स्तब्धजानु कुदक्षिणं वितस्त्यः पञ्चविस्तारे तदालीढं प्रकीर्तितम्। एवं प्रकारेण पादः एवं पुरतः पृष्ठतः एवं प्रकारेण एतादृशस्थितिः आलीढस्थितिः इत्युच्यते। प्रत्यालीढं रिवर्स्, प्रत्यालीढे प्रकर्तव्यं दक्षिणां पुरतः पदं, वामं त्वा कुञ्चितं कार्यं सदूरशरपातान्। आकाशभैरवतन्त्रे एवम् उक्तमस्ति प्रत्यालीढस्थानं। विशाखस्थानं, पादौ सविस्तरौ कार्यौ समौ हस्तप्रमाणतः, विशाखस्थानकं ज्ञेयं कूटलक्षस्य वेधने। विशाखस्थानं। समपदस्थानम्, अंगुष्ठगुल्पपाण्यग्र्यः श्लिष्टास्युः संहिता यदि दृष्टं समपदं स्थानम् एतल्लक्षत तथा। अग्निपुराणे विष्णुधर्मोत्तरे पाणिपादतले पृष्ठं सर्वेस्युः संहिता यदि दृष्टं समपदं स्थानम् एतल्लक्षणतस्तथा इति समपदस्थानम् उक्तमस्ति अग्निविष्णुधर्मोत्तरपुराणयोः। असमपदस्थानम्, असमे च पुरो वामे हस्तमात्रनितं वपुः। असमस्थानं रिवर्स् समस्थानस्य। एवं दद्दुरक्रमः, गरुडक्रमः, पद्मासनम् एवं प्रकारेण दृश्यन्ते। तत्र तल्लक्षणानि एवं निर्दिष्टानि वर्तन्ते। आकुञ्चितौ, आकुञ्चितोरुद्वौ, यत्र जानुभ्यां धरणीं गतौ, दुर्दुरक्रमः मित्याहुः स्थानकं दृढभेदने इति। दर्दुरक्रमः, गरुडक्रमः, पद्मासनक्रमः एवम्। एवं मण्डलः, हंसपादः, तत्र सम्पुटम् एवं जातः इत्यादि प्रकारेण तत्र स्थिति प्रकारभेदाः उक्ताः सन्ति। लक्ष्यं, लक्ष्यं यद् भवति स्थिरं चलः चलाचलं द्व्यचलम् इति वसिष्ठधनुर्वेदे शाङ्गधरे च लक्ष्यं चतुर्विधं प्रोक्तम्। नीतिप्रकाशे लक्ष्यम् अविचाल्यं सूक्ष्मं सुकुमारं गुरु अरि इति चतुर्विधम् उक्तम्। एवं
भूभृत् भेदश्चाविचाल्यं सूक्ष्मं गुञ्जादिभेदनं कुक्कुटाण्डोदकचु कुम्भानां भेदनं सुकुमारकं रक्षो गजादिदेहानां पातनं गुरुरुच्यते। यतोहि लक्ष्यच्छेदनम् आदौ तु अभ्यासविषये तत्र कुम्भादिभेदनं तत्र गुञ्जाभेदनं एतान् सर्वं वयं चित्रेषु द्रष्टुं शक्नुमः वयं सर्वेषु चलचित्रेषु तत्र एवं प्रकारेण। अनन्तरं व्यूहः, यतोहि युद्धे व्यूहानां रचनम् अत्यावश्यकं भवति। तत्र वीराणां विशिष्टपद्धत्या युद्धक्षेत्रे विभिन्न आकारेषु सेनायाः विनिवेशनम् एव व्यूहः इत्युच्यते। व्यूहस्वरूपं व्यूहरचना विधानं विभिन्न व्यूहाः इत्यादि विषयाः विभिन्न ग्रन्थेषु उक्ताः सन्ति। तत्र व्यूहरचनं निर्वचनं हलायुधकोशे एवम् उक्तमस्ति। समग्रस्य तु सैन्यस्य विन्यासस्थानभेदतः स व्यूह इति विख्यातो युद्धेषु पृथिवी भुजाम् इति हलायुधकोशे व्यूहस्य निर्वचनम् एवं दत्तमस्ति। प्रथमं तावत् अथर्ववेदे व्यूहरचना विधानं दृश्यते। सर्पवत् आकृत्या सेनायाः रक्षणं, शत्रुसैन्यात् कथं करणीयम् इत्ययं विषयप्रस्तावः उपलभ्यते। उत्तिष्ठं त्वं देवजनार्हदे सेनया सह भुञ्जमित्राणां सेनां भोगेभिः परिवारयः। भोगशब्दः अत्र सर्पव्यूहः इति अथर्ववेदे एवं व्यूहस्य विषयः आदौ उपलभ्यते इति तत्र ज्ञायते। शाङ्गधरसंहितायां सामान्यतः व्यूहविधिः एवम् उक्तः अस्ति। मुखे रथः, गजाः पृष्ठे, तत्पृष्ठे च पदातयः, पार्श्वयोश्च हयाः कार्या व्यूहस्यायं विधिस्मृतः। शाङ्गधरसंहितायाम् उक्तमस्ति। अत्र केचन सिम्बल्स् स्थापितानि सन्ति। मुखे रथः एवं गजाः पृष्ठे एवं तत्पृष्ठे च पदातयः, पार्श्वयोश्च हयाः कार्यः एवं व्यूहस्य रचनाविधिः उक्तः अस्ति शाङ्गधरसंहितायां। व्यूहस्य उरस्यं कक्षौ पक्षौ इमे त्रयः प्रधानाङ्गाः भवन्ति। कक्षौ पक्षौ उरस्यम् इति त्रयः प्रधानाङ्गाः भवन्ति। उरः कक्षौ पक्षौ मध्यं पृष्ठः प्रतिग्रहः कोटि इति व्यूहस्याङ्गाः सप्त प्रोक्ताः शास्त्रज्ञैः। सप्त इति केचन तत्र उक्तवन्तः। सप्त। अत्र बृहस्पतिशुक्रयोः मतभेदः वर्तते। यदि बृहस्पतिशुक्रयोः अनयोः द्वयोः मतभेदः दृश्यते। तत्र तेषां प्रकारेण कौटिल्यस्य अर्थशास्त्रे कौटिल्यः यतोहि पूर्वं बृहस्पतिशुक्राचार्य मतम् उल्लिख्य अनन्तरं स्वस्य मतस्य स्थापनं करोति। एवं पक्षा उरस्यां प्रतिग्रह इत्यौषणसो व्यूहविभागः। पक्षौ कक्षा उरस्यं प्रतिग्रहः इति बार्हस्पत्यः इति कौटिल्य अर्थशास्त्रे उक्तमस्ति। बहिपुरस्तात् कोट्यौ उरस्य मध्यं प्रतिग्रहः सैन्यपृष्ठदेशः इति उषणसोक्तः व्यूहभेदः। बृहस्पति किमुच्यते तत्र कथं वदति इत्युक्ते पक्षौ बृहस्पतिस्तात् कोट्यौ कक्षौ पश्चादन्ते पार्श्वौ उरस्यं मध्यं प्रतिग्रहः सैन्यपृष्ठम् इति षडवयवाः व्यूहस्य षट् अवयवाः भवन्ति इति बृहस्पतिः। एवं प्रकारेण शुक्रबृहस्पतियोः तत्र भेदः दृश्यते। एवं आहत्य एतेषु सप्तभेदेषु रथ हय गज पदातीनां नियोजनक्रमभेदेन विभिन्नाः व्यूहाः परिकल्प्यन्ते। यतोहि चतुरङ्गबैलं रथ हय गज पदातिदलम् एतेषां सेनानां तत्र नियोजनं क्रमभेदेन विभिन्नाः व्यूहाः परिकल्प्यन्ते। ते च व्यूहाः
दण्डव्यूहाः दण्डवत् भवन्ति दण्डव्यूहः भोगव्यूहः मण्डलव्यूहः असंहतव्यूहः इति प्रधानतया चतुर्विधाः भवन्ति अवान्तरभेदेन तेषां संख्या सहस्रशः भवति इति तदुक्तं नीतिप्रकाशे व्यूहाः सहस्रशो राजन् इति ज्ञेया मनीषिभिः इतोपि तेषां संख्यां वक्तुं न शक्नुमः अतः सहस्रशः भवितुमर्हति इति एवम् इतः पूर्वम् उक्तमं खलु दण्डव्यूहनं भोगव्यूहनं मण्डलो संहतो भोगो दण्डश्चेति मनीषिभिः कथिता प्रकृतिव्यूहा भेदास्तेषां प्रकीर्तितः इति कामन्दकनीतिसारे एवम् उक्तमस्ति व्यूहस्य व्यूहाङ्गाः सप्त प्रोक्ताः सन्ति तत्र कामन्दकनीतिसारानुसारम् उरः कक्षौ पक्षौ मध्यं पृष्ठः अतः आहत्य सप्त प्रोक्ताः सन्ति कामन्दकनीतिसारे मण्डलव्यूहः सर्वतोभद्रव्यूहः दुर्जयव्यूहः इति असंहृतव्यूहः कर्कटशृङ्गी काकपादी गोधिका इति भोगव्यूहः गोमूत्रिका अहिसञ्चारी शकटव्यूहः मकरव्यूहः परितन्तिकम् इति एवं दण्डव्यूहः प्रदरः दृढकः असह्यः चापः चापकुक्षिः प्रतिष्ठः सुप्रतिष्ठः शेनः विजयः सञ्चयः एवं प्रकारेण दण्डव्यूहभेदाः षोडश प्रोक्ताः सन्ति मण्डल असंहत भोग दण्ड एवं विष्णुधर्मोत्तरपुराणे तत्र व्यूहाः द्विविधाः प्रोक्ताः पाण्यङ्गरूपं द्रव्यरूपम् इति प्राणिभिः कृतव्यूहः द्रव्यैः कृतव्यूहः इति गजतुरगपदादिभिः निर्मितव्यूहः प्राण्यङ्गरूपः रथादिद्रव्यैः रचितव्यूहः द्रव्यरूपव्यूहः इति येषु द्विप्रकारकव्यूहेषु प्रधानाः गारुडः मकरः चक्रः शेनः अर्धचन्द्रः चन्द्रः शकटः सर्वतोभद्रः सूची इत्यादयः तत्र तेषां वर्णनम् एवं प्रकारेण वर्तते कुञ्जरं वा रथं चाश्व मारुहेदि मन्त्रितम् आरुह्य शिबिरात् राजा निष्क्रम्य समये शुभे देशे त्वदृष्टशत्रूणां कुर्यात् प्रकृतिकल्पनाम् इत्येवं प्रकारेण विष्णुधर्मोत्तरपुराणे 177 तम अध्याये तत्र व्यूहप्रकाराः एवं विस्तृततया वर्णिताः सन्ति एवं वसिष्ठधनुर्वेदे दण्डव्यूहः शकटव्यूहः वराह मकर सूचिव्यूहः एवमिति व्यूहाः निर्दिष्टाः सन्ति सर्वेषां व्यूहानां रचना विधानमपि उक्तमस्ति तत्र वसिष्ठधनुर्वेदे एवं शाङ्गधरसंहिते व्यूहान् एवम् असूचयत् अर्धचन्द्रं चक्रञ्च शकटं मकरं तथा कमलं श्रेणिकां गुल्मं व्यूहान् एवं प्रकल्पयेत् इति केचन व्यूहाः तत्र उल्लिखिताः वर्तन्ते शाङ्गधरसंहितायाम् एवं व्यूहरचना चित्रम् एवं प्रकारेण भवति तत्र हयाः रथाः गजाः पदातिदलम् एवं प्रकारेण तत्र भोगव्यूहभेदाः कामन्दकनीतिसारे एवम् उक्तमस्ति गोमूत्रिका अहिसञ्चारो शकटो मकरस्तथा भोगभेदा समाख्यातास्तथा परितन्तकः गोमूत्रिकां गवां मूत्रं रेखाकारो विभाव्यते अहेश्च सरणस्थानं चाहिसार्याभिधीयते दण्डपक्षो युगेरस्यः शकटस्तद्विपर्ययः मकरो व्यवकीर्णश्च शेषः कुञ्जरराजिभिः इत्येवं प्रकारेण कामन्दकरीतिसारग्रन्थे भोगव्यूहभेदाः एवं प्रकारेण उक्ताः सन्ति तत्र पश्यन्तु अत्र उपयुक्तानाम् उ अन्टे उरस्यं का अन्टे कक्षः प पक्षः प्र प्रतिग्रहः एवं मण्डलप्रकृतिव्यूहाः एवं प्रकारेण भवन्ति मण्डलव्यूहेषु सर्वतोभद्रः एकः दुर्जयः एकः एवं प्रकारेण सेनासन्निवेशः भवति तत्र असंहतिप्रकृतव्यूहः एवं प्रकारेण भवति कर्कटकशृङ्गी काकपादी इति अत्र पश्यन्तु भोगव्यूहभेदाः दण्डप्रकृति प्रदरः
तृढकः इति, असह्यव्यूहः चापव्यूहः, चापकुक्षिः, एवं प्रतिष्ठः, सुप्रतिष्ठः, शेनः गरुडवत् शेन, विजयः अत्र पश्यन्तु विजयव्यूहः, सञ्जयः एवं प्रकारेण कामन्दकनीतिसारे, विष्णुधर्मोत्तरपुराणे, अग्निपुराणे एवं वसिष्ठधनुर्वेदे, शाङ्गधरसंहितायां एतेषु ग्रन्थेषु तत्र विभिन्नप्रकाराः व्यूहाः तत्र वर्णिताः सन्ति। केषुचन ग्रन्थेषु व्यूहस्य रचनाविधानम् इत्यादि विषयान् तत्र विषयाः उक्ताः सन्ति, केषुचन ग्रन्थेषु नोपलभ्यन्ते। एवं प्रकारेण आहत्य व्यूहरचनाविधानम् एवं प्रकारेण दृश्यते तत्र धनुर्वेदग्रन्थेषु। एवं तत्र रामकृतगरुडव्यूहः एतावत्पर्यन्तं लक्षणं तत्र लक्षणानि निर्दिष्टानि सन्ति। तत्र वाल्मीकिरामायणे युद्धकाण्डे रामकृतगरुडव्यूहः एवं वर्णितः वर्तते। एवं वृक्षशिलाभिश्च पूरयित्वा महार्णवत् द्वारमावृत्य लङ्काया रामस्तिष्ठति सायुधः, गारुडं व्यूहमास्थाय वानरैर्बहुभिर्वृतः, मां विसृज्य महातेजा लङ्कामेवोपवर्तते इति इत्येवं प्रकारेण वाल्मीकिरामायणे युद्धकाण्डे रामकृत गरुडव्यूहस्य विषयः उपलभ्यते। एवं भीष्मकृत गरुडव्यूहः, एवं तत्र महाभारते भीष्मपर्वणि भीष्मेन रचित गरुडव्यूहस्य वर्णनम् एवं विद्यते। गारुडञ्च महाव्यूहं चक्रे शान्तनवस्तदा, गरुडस्य स्वयं तुण्डे पिता देवव्रतस्तव, चक्षुषी च भरद्वाजः कृतवर्मा च सात्वतः, अश्वत्थामा कृपश्चैव शीर्षमास्ताय यशस्वी इत्येवं प्रकारेण तत्र भीष्मपर्वणि 52 तमे अध्याये तत्र गरुडव्यूहः एवं प्रकारेण दृश्यते महाभारते। तत्र पश्यन्तु शेनवत् अन्तर्जालचित्रमेव तत्र एवं प्रकारेण दृश्यते शेनव्यूहः नाम गरुडव्यूहः। क्रौञ्चव्यूहः, तत्र क्रौञ्चपक्षे आकारेण कृतव्यूहः एवं प्रकारेण दृश्यते। एवं शकटव्यूहः, शकटव्यूहस्य शकटवत् भवति तत्र शकटव्यूहः। एवं सर्वतोमुखव्यूहः, महाभारते भीष्मरचित सर्वतोमुखव्यूहः एवमुक्ता महीपाला भीष्मेन भरदर्षभ, निर्ययुस्वान्यनीकानि शोभयन्तो रथोत्तमैः, श्वेतश्चित्रैः पताकाभिः ध्वजवारणवाजिभिः, तान्यनीकान्यशोभन्त रथैरथपदातिभिः, भेरी पनवशब्दैश्च बभूवाकुलिता मही, काञ्चनाङ्गदकेयूरैः कार्मुकैश्च महारथाः इत्येवं प्रकारेण तत्र सेनासन्निवेशक्रमः तत्र सर्वतोमुखव्यूहे कथमस्ति इति तत्र महाभारते भीष्मपर्वणि वर्णितं वर्तते। अर्जुनकृत अर्धचन्द्रव्यूहः, व्यूढं दृष्ट्वा तु तत्सैन्यं सव्यसाची परन्तपः, दुष्टद्युम्नेन सहितः प्रत्यव्यूहत संयुगे, अर्धचन्द्रेण व्यूहेन व्यूहं तमतिदारुणं, दक्षिणं शृङ्गमास्थाय भीमसेनो व्यरोचत, नानाशास्त्रौढसम्पन्नैः नानादेश्यै नृपैर्वृतः। एवं प्रकारेण अर्जुनकृत अर्धचन्द्रव्यूहः भीष्मपर्वणि दृश्यते। एवं मण्डलाकाररूपेण, एवं पद्मवत् पद्माकाररूपेण पद्मव्यूहः अत्यन्त सुप्रसिद्धः वर्तते। तत्र अभिमन्युविषये पद्मव्यूहः इत्येवं प्रकारे इतः पूर्वं सम्पूर्ण नाम पद्मव्यूहः अत्र केवलम् एक तत्र पटलरूपेण पत्ररूपेण। सर्पव्यूहः अत्र पश्यन्तु, गजाः एवं पदातितलम् अश्वाः एवं प्रकारेण सर्पाकारवत् दृश्यते सर्पव्यूहः। एवं प्रकारेण धनुर्विद्या विषयाः धनुर्वेदविषयाः संस्कृतवाङ्मये विस्तृततया उपलभ्यन्ते। किन्तु एकः प्रश्नः उदेति तत्र भवत्येव,
इतोपि तत्र इदानीं तत्र धनुर्वेदः कथम् उपयोगकरः भवति अस्माकं कृते इति। किन्तु इदानीमपि उपयोगकरः भवति अवश्यम्। इदानीं तत्र आन्ध्रप्रदेशे अस्माकं सुपरिचितः वर्तते, तत्र कडप इति कश्चन ग्रामः, तत्र पट्टणं विद्यते। तत्र एकः एवं धनुर्विद्यां गुरोः मुखात् अधीत्य इदानीं गुरुकुलं तत्र चालयति। तत्र इदानीं शिष्याः तत्र नाम केवलं तत्र चित्तैकाग्र्यमेव अस्य फलमिति इदानीम् आधुनिककाले फलमिति वक्तुं शक्यते। एवं तत्र इदानीं भारतीय प्राचीन युद्धतन्त्रं कथमस्ति इति, तेषां वैभवं कथमस्ति इति केवलं धनुर्वेदग्रन्थाधारेणेव ज्ञातुं प्रभवामः। अन्यथा अस्माकं न ज्ञायते एव, अस्माभिः न ज्ञायते एव। एवं तत्र एकाग्रता इतोपि व्यायामरूपेण, इतोपि मानसिकस्थैर्यं तत्र एवं व्यायामरूपेण व्यायामक्रीडा इव अपि इदानीं भवितुमर्हति। इदानीं तत्र विदेशेषु इदानीम् आटविकाः भवन्त्येव। आटविकानां तत्र प्रधाना वृत्तिः भवति तत्र किं तत्र जन्तूनां संहारं कृत्वा तत्र खादन्ति। इदानीमपि तादृशाः जनाः सन्ति तत्र तादृशजनानां कृते इतोपि बाणौ एव जीविकायाः आधारभूतौ भवतः। अतः एवं प्रकारेण इदानीम् आधुनिककाले इदानीं धनुर्विद्यायाः उपयोगाः इमे भवितुमर्हन्ति इति वक्तुं शक्यते। एवं तत्र अस्माकं अनेके ग्रन्थाः, द्वित्राः ग्रन्थाः एव इदानीं धनुर्वेदग्रन्थाः उपलभ्यन्ते। बहवः ग्रन्थाः नष्टाः तत्र मातृकाग्रन्थालयेषु वर्तन्ते। तेषां ग्रन्थानां प्रकाशनं करणीयम्। एवमेव एतादृशविषयाः, तत्रापि भारतीययुद्धतन्त्रविधानं पूर्वं कथमासीत् इति तेषां वैभवं ज्ञातुम् अयं च विषयः उपयोगकराय भवति इति अहं विनिवेद्य विरमामि। धन्यवादः। ये केऽपि प्रश्नाः भवन्ति चेत् प्रष्टुमर्हन्ति, यथामति समाधातुं प्रयतिष्ये। तत् इदानीम् अन्म्यूट् कर्तुं शक्नोति। नमस्कारः। वेदः तथा उपवेदः मध्ये को वेदः इति मम सन्देहः। यतोहि उपवेदत्वेन तत्र एते शब्दाः सर्वे अनन्तरम् आगताः मैडम्। तत्र एते शब्दाः अनन्तरम् आगताः सर्वन्तौ पुनः। इदानीं पश्यन्तु, पुनः एकः एव वेदः आसीत्। वेदः नाम चतुर्णां वेदानां यतोहि मन्त्रसङ्कलनरूपम् एकः एव वेदः आसीत्। तदनन्तरम् इदानीं तु बहवः विषयाः एवमेव सन्ति। तत्र अनन्तरम् एतेषां विभागाः अस्माकम् आनुकूल्याय, अस्माकं सौकर्याय एते विषयाः तत्र आगताः इति वक्तुं शक्यते। इदानीं पुराणानि पश्यन्तु, पुराणम् एकमेव आसीत् इति तत्र पद्मपुराणे उक्तमस्ति। शतकोटिप्रविस्तरं शतकोटिलक्षात्मकपुराणं तत्र देवलोके इदानीमपि अस्ति। अल्पायुष्य, यतोपि इदानीम् अल्पवेदाः अल्पायुष्काः वयं सर्वेपि, एतेषाम् अनुकूलाय इदानीं 4 लक्षपरिमित पुराणं मया रच्यते इति तत्र पद्मपुराणे तत्र व्यासेन उक्तं वर्तते। एवं प्रकारेण तत्र अस्माकं सौलभ्याय एवं एतेषां क्रमः, एतेषां विभागः कृतः इति ज्ञायते मैडम् तत्र। किन्तु अनयोः द्वयोः भेदः इति तत्र कुत्रापि न लिखितं, किन्तु ते एव तत्र
बीजरूपेण यत्र वेदे प्रतिपादिताः विषयाः एव बीजान् आधारीकृत्य अनन्तरं ऋषिसदृशाः वसिष्ठ विश्वामित्र ऋषयः ऋषिकल्पाः तत्र अनन्तरं तत्र एतान् ग्रन्थान् रचितवन्तः इति ज्ञायते। तावदेव मेडम्। उपवेदे स्वराः सन्ति वा? किन्तु स्वराः न सन्ति मेडम्, यतोहि तत्र श्लोकरूपेणैव अस्ति। इदानीं वसिष्ठधनुर्वेदः, यतोहि मूलवेदः इदानीम् अस्माकं नोपलभ्यते। अतः मूलवेदे तत्र मन्त्राणां स्वराः सन्ति वा न वा इति वयं ज्ञातुं न प्रभवामः, यतोहि मूलवेदः नष्टः इति। गान्धर्ववेदं लभ्यते वा? गान्धर्ववेदः अपि मूलवेदः नोपलभ्यते मेडम्, यतोहि सामवेदः एव। सामवेदे सहस्रपत्मा सामः खलु, सामवेदः एव गान्धर्ववेदे। सामवेदादेव सर्वे तत्र स्वराः तत्र रागाः इत्यादि विषयाः तत्र आगताः इति। तत्र गान्धर्ववेदे तत्र लक्षणप्रतिपादकाः ग्रन्थाः अनन्तरकाले बहवः ग्रन्थाः, इदानीं चतुर्दण्डी प्रकाशिका, एवं तत्र सङ्गीतरत्नाकरः इत्यादि ग्रन्थाः अस्माकम् इदानीं वाङ्मये उपलभ्यते। किन्तु सः तत्र रानायनीय केवलं तिस्राः शाखाः एव इदानीं उपलभ्यन्ते। तत्र रानायनीय इत्यादि शाखाः, तासु शाखासु यतोहि स्वरक्रमः एवं गाने भेदाः अस्माभिः द्रष्टुं शक्यते मेडम् तत्र तदाधारेण। किन्तु सामवेदः उपलभ्यते, किन्तु तत्र गान्धर्ववेद उपवेदनाम्ना मम तु न ज्ञायते मेडम्, मया न दृष्टम्। धन्यवादः आचार्य। नमस्कारः आचार्य। धनुर्वेदस्य कालावधिं ज्ञातुम् इच्छामि। इत्युक्ते एतेषु उक्तेषु ग्रन्थेषु अर्वाचीनः ग्रन्थः कः, अतीव प्राचीनः ग्रन्थः कः, कदा आरभ्य अस्य विकसनं स्थगितम् अभवत् इति कालस्य विषये किमपि वक्तुं शक्यते वा? कालस्य इतोपि मया दृष्टाः ग्रन्थाः त्रयः प्रधानग्रन्थाः। एकः वसिष्ठधनुर्वेदः, नीतिप्रकाशिका इति, अपरञ्च वसिष्ठसाङ्गधरसंहितायामेव अयं धनुर्वेदः। अत्र कालीनाः ग्रन्थाः एवं एतेषु ग्रन्थेषु तत्र प्राचीनः वसिष्ठधनुर्वेदः इति एव वक्तुं शक्नुमः। किन्तु कालविषये किञ्चित् तत्र एषः विषयः परिशोधनविषयः। एतस्मिन् क्षेत्रे परिशोधनम् अत्यन्त नाम कुत्र विरलतया भवति। इतोपि अत्र पुनः पुनः अपि कर्तव्यस्य आवश्यकता अस्ति इति मे मतिः। महोदय, पुरातन वस्तु प्रदर्शनशालायां बहूनि शस्त्राणि सन्ति खलु? तस्य कृते कर्म जातं वा न? आयुधानामानि संज्ञानि आयुधानां नामानि पूर्वमासन् सार्। इदानीं तु तेषां नामानि यत्र म्यूजियम्स् मध्ये वयं पश्यामः, तेषां नामानि तत्र न उल्लिख्यन्ते सार्, यतोहि ते न जानन्ति। तु तेषु वर्णनम् उपलभ्यते। इदानीं प्रकारं, यतोहि तत्र बाणानाम् आकृतिम् अनुसृत्य अयञ्च ग्रन्थः तत्र वैणिकमिति शाङ्गिकमिति प्रकारेण वयं ज्ञातुं प्रभवाः, किन्तु तथा ते एनं विषये न जानन्ति। अत्र वाङ्मय साहित्यज्ञानेन तत्र प्राक्टिकल् रूपेण तान् विषयान् वयं नाम अस्माभिः तत्र कर्तुं न शक्यते इत्येवं प्रकारेण तत्र प्राब्लम् एवं प्रकारेण वर्तते। किन्तु तेषां नामानां स्थापनेन समाजाय तत्र समाजस्य उपयोगाय भवति इति भवतां। आम् महोदय। अनन्तरं महोदय वदन्तु सर। देवदानयुद्धेषु के व्यूहाः सन्ति इति? देवदानवसङ्ग्रामाः कति नाम कतिवारं कदा कदा अभवन् इति तत्र पुराणेषु उल्लिखिताः सन्ति सर। तेषां नामान्यपि उल्लिखितानि सन्ति, किन्तु तत्र नाम तस्य स्वरूपम् एवं प्रकारेण एतयोः द्वयोः तत्र सङ्ग्रामः एतस्मिन् काले भवति इत्येवं प्रकारेण तत्र निर्दिष्टः वर्तते। किन्तु
स्वरूपम् इत्यादि विषयाः तत्र न उल्लिखिताः सर् नामानि अनन्तरं ललिता परः पैटारिका भण्डासर्योः युद्धं कृते सर् तत्र यतोहि इदानीम् आयुधविशेषाः वयं तत्र देवतानां चित्रविषये ध्यानविषये आयुधानां नामानि उल्लिख्यन्ते तत्र यतोहि तत्र शिल्पकलायां यतोहि ध्यानमूर्ति अस्माभिः तत्र उपास्य मन्त्र ध्यानमूर्तिः या भवति ध्यानमूर्तिः तस्य एतेषाम् आयुधानां नामानि सर्वाण्यपि आगच्छन्ति एवं प्रकारेण विशेषान् वयं ज्ञातुं शक्नुमः। धन्यवादः महोदय। इतोपि सन्ति वा? इतोपि सन्ति वा? एवं एतावत्पर्यन्तम् एनम् अवसरं कल्पितवद्भ्यः अस्माकं संस्कृतपरिषदः निदेशकवर्येभ्यः एवम् अत्यन्तश्रद्धया अत्र ओके सर् जयकिशन् नमस्ते धन्यवादः। तत्र अस्माकं निदेशकवर्येभ्यः आचार्य पिन्ना मधुसूदन महोदयेभ्यः एवं अत्यन्तश्रद्धया एतावत्पर्यन्तं भवन्तः श्रद्धया श्रुतवन्तः भवद्भ्यः सर्वेभ्यः अपि धन्यवादान् प्रकटयामि, धन्यवादान् वितनोमि। एवं श्वः यथासमये भवन्तः सर्वेपि समागच्छन्तु। तत्र आधुनिकपदार्थविज्ञानम् अधिकृत्य व्याख्यानं भविष्यति। CSR प्रभु इति सैण्टिस्ट् तत्र भवन्तः सकाले आगच्छन्तु इति सर्वान् सविनयं प्रार्थये शान्तिमन्त्रेण समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। नमस्ते। धन्यवादः सर। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः। नमस्कार महोदय, धन्यवादः।